विशुः परेण नाकं निहितं गुहायां विभ्राजते यज्ञतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमक्ष्यन्ति सर्वे दहरं विपाकं दहमेश्वभूतं यत्पुण्डरीकं पुरमध्यसर्गस्थं तत्रापि लहरे गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदातौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः ॐ श्री गुरुवे महागुरुवे शान्तिकला गुरुवे शिवात्मविद्या गुरुवे पुरागुरुवे विश्वजगद्गुरुवे विशुद्धचेष्टा गुरुवे सुधे गुरुवे भक्तियशो गुरुवे प्रसादतेजो गुरुवे शुभा गुरुवे मद्गुरुवे गुरुवे शिवाधव जय गुरु बसवेश हर महादेव जय गुरु सिद्धलिंगेश